श्री महागणपति वज्र पंजर कवच विनियोगः। ओम अस्य श्री महागणपति वज्र पंजर कवचस्य श्री भैरव ऋषिः गायत्री छंदः श्री महागणपतिर्देवता गंग बीज ह्रीं शक्तिः कुरु कुरु कीलकं वज्र विद्या सिद्ध्यर्थे महागणपति वज्र पंजर कवच पाठे विनियोगः। ध्यान विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षा प्रदक्षं साक्षात् सर्वापदासु प्रशमन सुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयशमनं विघ्नराजं नमामि। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेवतु हेरम्बो गण्डौ मे मोदकाशनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान् ममेकदन्तो व्याद् वक्रतुण्डो वतादृशां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं विश्वेश्वरोऽवतु मेढे मेवतु सौभाग्यो भृङ्गिरेटे च गुह्यकं विराटकोऽवतादूरो जानु मे पुष्पदन्तकः जङ्घे मम विकरतो व्याद् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधोलोहितोऽवतु पादपृष्ठं सुन्दरो नोपुराढ्यो वपुरमम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत् स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याद् आग्नेये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकायो वायौ कालाग्निभैरवः उत्तरे मां सितास्यो व्याद् ऐशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्या निशिपात्रं सदावतु कलशो मां निशीथे व्या निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः। ओम ओम राजकुले हौं हौं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शौं शौं जलभये क्लीं क्लीं वनान्ते वपु ग्लौं ग्लूं ग्लें ग्लं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं गौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु। इतेदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्थापारलौकिकीं यं यं कामयते कामं तं तं प्राप्नोति पाठतः
अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुति मे वतु हेरम्बो गण्डौ मे मोदकाशनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान्ममेकदन्तो व्याद् वक्रतुण्डो वतादृशां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं विश्वेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिरेटे च गुह्यकं विराटकोऽवतादूरो जानु मे पुष्पदन्तकः जङ्घे मम विकरतो व्याद् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधोलोहितोऽवतु पादपृष्ठं सुन्दरो नोपुराढ्यो वपुरमम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत् स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याद् आग्नेये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकायो वायौ कालाग्निभैरवः उत्तरे मां सितास्यो व्याद् ऐशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्या निशिपात्रं सदावतु कलशो मां निशीथे व्या निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः। ॐ ॐ राजकुले हौं हौं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शौं शौं जलभये क्लीं क्लीं वनान्ते वपु ग्लौं ग्लूं ग्लें ग्लं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं गौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु। इतेदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकीं यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुति मे वतु हेरम्बो गण्डौ मे मोदकाशनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः
दन्तान्ममेकदन्तो व्याद् वक्रतुण्डो वतादृशां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्याजयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं विश्वेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिरेटे च गुह्यकं विराटकोऽवतादूरो जानु मे पुष्पदन्तकः जङ्घे मम विकरतो व्याद् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधोलोहितोऽवतु पादपृष्ठं सुन्दरो नोपुराढ्यो वपुरमम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत् स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याद् आग्नेये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकायो वायौ कालाग्निभैरवः उत्तरे मां सितास्यो व्याद् ऐशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्या निशिपात्रं सदावतु कलशो मां निशीथे व्या निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हौं हौं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शौं शौं जलभये क्लीं क्लीं वनान्ते वपु ग्लौं ग्लूं ग्लें ग्लं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं गौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतेदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकीं यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेवतु हेरम्बो गण्डौ मे मोदकाशनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान्ममेकदन्तो व्याद् वक्रतुण्डो वतादृशां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्याजयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं विश्वेश्वरोऽवतु
मेढेमेवतु सौभाग्यो भृङ्गिरेटे च गुह्यकम् विराटकोऽवतादूरो जानु मे पुष्पदन्तकः जङ्घे मम विकरतो व्याद् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधोलोहितोऽवतु पादपृष्ठं सुन्दरो व्या नोपुराढ्यो वपुरमम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत् स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याद् आग्नेये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकायो वायौ कालाग्निभैरवः उत्तरे मां सितास्यो व्याद् ऐशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्या निशिपात्रं सदावतु कलशो मां निशीथे व्या निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हौं हौं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शौं शौं जलभये क्लीं क्लीं वनान्ते वपु ग्लौं ग्लूं ग्लें ग्लं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं गौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतेदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकीं यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेवतु हेरम्बो गण्डौ मे मोदकाशनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान् ममेकदन्तो व्याद् वक्रतुण्डो वतादृशां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्या जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं विश्वेश्वरोऽवतु मेढेमेवतु सौभाग्यो भृङ्गिरेटे च गुह्यकम् विराटकोऽवतादूरो जानु मे पुष्पदन्तकः जङ्घे मम विकरतो व्याद् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधोलोहितोऽवतु पादपृष्ठं सुन्दरो व्या नोपुराढ्यो वपुरमम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सप्तगणोऽवतु पादादिमूर्धपर्यन्तं
वपुः पातु विनर्तकः विस्मारितं तु यत् स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याद् आग्नेये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकायो वायौ कालाग्निभैरवः उत्तरे मां सितास्यो व्याद् ऐशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्या निशिपात्रं सदावतु कलशो मां निशीथे व्या निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हौं हौं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शौं शौं जलभये क्लीं क्लीं वनान्ते वपु ग्लौं ग्लूं ग्लें ग्लं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं गौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकीं यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुति मे वतु हेरम्बो गण्डौ मे मोदकाशनः द्वे मातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान् ममेकदन्तो व्याद् वक्रतुण्डो वतादृशां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं विश्वेश्वरोऽवतु मेढे मेवतु सौभाग्यो भृङ्गिरेटे च गुह्यकं विराटकोऽवतादूरो जानु मे पुष्पदन्तकः जङ्घे मम विकरतो व्याद् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधोलोहितोऽवतु पादपृष्ठं सुन्दरो व्या नोपुराढ्यो वपुरमम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत् स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याद् आग्नेये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकायो वायौ कालाग्निभैरवः उत्तरे मां सितास्यो व्याद् ऐशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे
दन्तमालादिनान्तेव्या निशिपात्रं सदावतु कलशो मां निशीथेव्या निशां ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः। ॐ ॐ राजकुले हौं हौं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शौं शौं जलभये क्लीं क्लीं वनान्ते वपु ग्लौं ग्लूं ग्लें ग्लं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं गौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु। इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च। तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवीं करस्था पारलौकिकीं। यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत्। इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेवतु हेरम्बो गण्डौ मे मोदकाशनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान् ममेकदन्तो व्याद् वक्रतुण्डो वतादृशां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं विश्वेश्वरोऽवतु मेढे मेवतु सौभाग्यो भृङ्गिरेटे च गुह्यकं विराटकोऽवतादूरो जानु मे पुष्पदन्तकः जङ्घे मम विकरतो व्याद् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधोलोहितोऽवतु पादपृष्ठं सुन्दरो नोपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत् स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याद् आग्नेये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकायो वायौ कालाग्निभैरवः उत्तरे मां सितास्यो व्याद् ऐशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्या निशिपात्रं सदावतु कलशो मां निशीथे व्या निशां ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः। ॐ ॐ राजकुले हौं हौं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शौं शौं जलभये क्लीं क्लीं वनान्ते वपु ग्लौं ग्लूं ग्लें ग्लं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं गौं
नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकीं यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेवतु हेरम्बो गण्डौ मे मोदकाशनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान्ममेकदन्तो व्याद् वक्रतुण्डो वतादृशां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं विश्वेश्वरोऽवतु मेढे मेवतु सौभाग्यो भृङ्गिरेटे च गुह्यकं विराटकोऽवतादूरो जानु मे पुष्पदन्तकः जङ्घे मम विकरतो व्याद् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधोलोहितोऽवतु पादपृष्ठं सुन्दरो नोपुराढ्यो वपुरमम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत् स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याद् आग्नेये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकायो वायौ कालाग्निभैरवः उत्तरे मां सितास्यो व्याद् ऐशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्या निशिपात्रं सदावतु कलशो मां निशीथे व्या निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः। ॐ ॐ राजकुले हौं हौं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शौं शौं जलभये क्लीं क्लीं वनान्ते वपु ग्लौं ग्लूं ग्लें ग्लं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं गौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु। इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकीं यं यं कामयते कामं
तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुति मे वतु हेरम्बो गण्डौ मे मोदकाशनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान् ममेकदन्तो व्याद् वक्रतुण्डो वतादृशां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं विश्वेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिरेटे च गुह्यकं विराटकोऽवतादूरो जानु मे पुष्पदन्तकः जङ्घे मम विकरतो व्याद् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधोलोहितोऽवतु पादपृष्ठं सुन्दरो नोपुराढ्यो वपुरमम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत् स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याद् आग्नेये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकायो वायौ कालाग्निभैरवः उत्तरे मां सितास्यो व्याद् ऐशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्या निशिपात्रं सदावतु कलशो मां निशीथे व्या निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः। ॐ ॐ राजकुले हौं हौं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शौं शौं जलभये क्लीं क्लीं वनान्ते वपु ग्लौं ग्लूं ग्लें ग्लं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं गौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु। इतेदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकीं यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी।